येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। तत्र वयं ह्यः पर्यन्तं वायुऋतुपुत्र पितृषसो यत् अनन्तरं वीमृतः तावत्पर्यन्तं पठितवन्तः। पित्र्यम् उषस्यम् इति पर्यन्तं पठितवन्तः। अग्रिमं सूत्रं तत्र एवमस्ति, किं किमस्ति तत्र इति पश्यामः। द्यावा पृथिवी शुनासीर मरुत्वद् अग्निशोम वास्तोष्पदि गृहमेधाच्छ च इति सूत्रम् अस्ति। द्यावा पृथिवी इति अस्ति, शुनासीर मरुत्वद् अग्निशोम वास्तोष्पति गृहमेध इति शब्दाः। एतेभ्यः छप्रत्ययः यत् प्रत्ययः च भवति इति अर्थः। सास्य देवता इत्यर्थे छ च इति उक्तम्। छ च इति। तर्हि एतस्य सूत्रस्य पूर्णविवरणाय किं किं तत्र द्विपदं सूत्रमस्ति। द्यावा पृथिवी शुनासीर मरुत्वत् अग्निशोम वास्तोष्पदि गृहमेधात् समाहारद्वन्द्वः छ प्रत्ययः च इति त्रिपदं सूत्रम्। यत् इति अनुवर्तते पूर्वसूत्रात्। वायुऋतु पुतृषसो यत् इति सूत्रात् यत् इति अनुवर्तते। छ इति तत्र अस्ति एव, छ प्रत्ययः तु तत्र अस्ति एव। तर्हि यत् पुनः सास्य देवता इति भवति। अत्र तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परस्य। तर्हि अत्र एतेभ्यः शब्देभ्यः के के शब्दाः पुनरेकवारं पश्यतु। द्यावा पृथिवी, शुनासीर, मरुत्वत्, अग्निशोम, वास्तोष्पति, गृहमेध इति एते शब्दाः। तेभ्यः सा अस्य देवता इत्यर्थे, सा अस्य देवता इत्यर्थे यत् प्रत्ययः अपि भवति, छ प्रत्ययः अपि भवति। एवम् अस्ति। तर्हि उदाहरणानि पश्यामः। अणः तत्र एकैकं पश्यामः। द्यावा पृथिवीयं, द्यावा पृथिव्यम् इति रूपद्वयम्। द्यावा पृथिवी देवता, द्यावा पृथिव्यौ, द्यावा पृथिव्यौ देवता, देवते यस्य इति द्विवचनं। द्यावा पृथिव्यौ देवते यस्य इत्यर्थे अनेन सूत्रेण छ प्रत्ययः, छ प्रत्ययः। तर्हि छ प्रत्ययः भवति चेत् द्यावा पृथिवी, द्यावा पृथिवी छ, छ प्रत्ययस्य स्थाने इ आदेशः। द्यावा पृथिवी य,
द्यावा पृथिवी इय इति स्थिते यस्य इति च इति इकारलोपः द्यावा पृथिवीय सुप्रत्ययमादेशे पूर्वरूपे द्यावा पृथिवीयम् इति छप्रत्ययस्य प्रथमं रूपम् छावा पृथिव्यम् इति यत् प्रत्ययस्य रूपं भवन्तः जानन्ति यत् वयं ह्यः अपि कृतवन्तः छाया द्यावा पृथिवी या तत्र इकारस्य लोपः भवति यस्य इति च इति तर्हि द्यावा पृथिव या द्यावा पृथिवी द्यौश्च पृथिवी च द्यावा पृथिव्यौ इति अस्ति द्यौश्च पृथिवीश्च द्यावा पृथिव्यौ इति द्यावा पृथिव्यौ इति तत्र एतस्य द्यौ इति आकाशः पृथिवी इति भूमि यत्र देवता एतस्य हविषः देवता आकाशः तथा भूमि इत्यर्थः तदर्थं भूमिदेवता अनन्तरम् आकाशदेवता शुनासीर्यम् अथवा शुनासीर्यम् इति रूपद्वयम् शुनासीर्यम् शुनासीर्यम् इति शुनः वायुः सीरः आदित्यः शुनः वायुः शुनो नाम वायुः पश्यतु अत्र शुनासीर्यः शुनः वायुः सीरः आदित्यः शुनश्च सीरश्च शुनासीरौ इति देवताद्वन्द्वे च इति अनङ्गादेशः शुनासीरौ अस्य स्तः इति शुनासीरः वायुवादित्यवान् इन्द्रो विवक्षितः इति वेदभाष्ये भट्टभास्करः वायुवादित्यः इत्यर्थः भवति यदस्य वायु आदित्यः वायुः शुनः सीरः आदित्यः वायुवादित्यवान् इन्द्रः विवक्षितः इन्द्रस्य विवक्षा अस्ति शुनासीरो देवता अस्य इति विग्रहः शुनासीरौ देवता अस्य शुनासीरौ देवते अस्य इत्यपि अस्ति देवता द्वन्द्वे चिन्ता तत्र भवन्तः जानन्ति यदा छप् प्रत्ययः भवति चेत् शुनासीरीयं यत् प्रत्ययः भवति चेत् शुनासीर्यं तत्र पुनः विशेषतया इदानीं प्रक्रिया दर्शनीया नास्ति पूर्वप्रक्रियाः स्मरन्तु तत्र शुनासीर्यं छप् प्रत्ययः ई आदेशः शुनासीरीयं यत् प्रत्ययः भवति चेत् शुनासीर्यम् इति भवति पुनः किमस्ति शुनासीर्यं भवति मरुत्वान् देवता अस्य इत्यर्थे मरुत्वतीयम् मरुत्वान् देवता इन्द्रः अस्ति मरुत्वान् इत्युक्ते इन्द्रः मरुतः अस्य सन्ति इति मरुत्वान् इति रुद्रः इन्द्रः मरुतः अस्य सन्ति इति मरुत्वान् मरुत्वान् इत्युक्ते इन्द्रः मरुत्वान् देवता अस्य इत्यर्थे किं भवति मरुत्वतीयम् इति रूपं भवति मरुत्वतीयम् एकं मरुत्वतीयम् इति रूपम् अपरं तु मरुत्वत्यं छप् प्रत्यये मरुत्वतीयं यत् प्रत्यये मरुत्वत्यम् अग्रिमं रूपमस्ति किमस्ति मरुत्वति अग्निशोमौ देवते अस्या इति अग्निशोमीयम् अग्निशोमौ देवते अग्निशोमौ देवते इति अग्निशोमीयम् एकं रूपम् अग्निशोमीयं छप् प्रत्यये अपरं रूपम् अग्निशोम्यम्
यत् प्रत्यय वास्तुनः पतिः वास्तोष्पतिः वास्तुनः पतिः वास्तोष्पतिः रुद्रः निपातनाद अनुक्ति तत्र षत्वं च रुद्रः खलु वै वास्तोष्पतिः इति ब्राह्मणे अस्ति रुद्रः खलु वै वास्तोष्पतिः रुद्रः खलु इति अमरस्तु इन्द्रपर्यायेषु वास्तोष्पतिः सुरस्पतिः इत्याह अमरकोशे इन्द्रपर्याय रूपेण दत्तमस्ति वास्तोष्पतिः इति रूपम् परन्तु अन्यत्र वास्तोष्पतिः रुद्रः तर्हि वास्तोष्पतिः देवता अस्य वास्तोष्पतिः देवता अस्य इत्यर्थे वास्तोष्पतीयं वास्तोष्पत्यं हविः इति भवति गृहमेध शब्दः गृहमेधीयम् इति शब्दः गृहमेध देवता अस्ति इत्यर्थे तत्र अस्ति गृहमेधो देवता अस्य इति गृहमेधीयं गृहमेध्यम् इति शब्दद्वयम् छप्रत्यये गृहमेधीयं यत् प्रत्यये गृहमेध्यम् गृहमेधः देवता ऋग्वेदे अस्ति अयं शब्दः तत्र एतावदेव अत्र वक्तव्यमस्ति एतेन सह तत्र अणः पत्युत्तरपदान्यस्य अपवादः इति उक्तं कारणम् अत्र वास्तोष्पति इति अस्ति खलु वास्तोष्पति पत्युत्तरपदान्यः इति अस्ति दित्यादित्य पत्युत्तरपदान्यः इति पूर्वं पठितवन्तः तर्हि अस्य अपवादः एषः इति अस्ति अस्तु अग्रिमं सूत्रम् अग्नेर्ढक् अग्रिमं सूत्रमस्ति अग्नेर्ढक् प्रत्ययविधायकं सूत्रम् सास्य देवता इति अत्र भवति अधिकारः तद्धिताः इति अधिकारः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च तदनुसारं किं भवति प्राग्दीव्यदीयेषु अर्थेषु किं भवति अत्र अयम् अग्निशब्दात् ठक् प्रत्ययः भवति इत्यर्थः अणः अपवादः देवतावाची अग्निप्रातिपदिकात् षष्ट्यर्थे सास्य देवता इत्यर्थे ठक् प्रत्ययः भवति ठक् प्रत्ययः भवति कित् अस्ति ककारः इत्यस्ति कित् अस्ति तर्हि तत्र आग्नेयम् इति रूपं भवति आग्नेयम् मूलशब्दः अग्निः मूलशब्दः अग्निः अग्निः देवता अस्याम् अग्निः देवता अस्याम् इति विग्रहवाक्यम् अग्निः देवता अस्य इति विग्रहवाक्यम् अग्निशब्दात् ढक् प्रत्ययः ककारः इत्थ ढ प्रत्ययस्य स्थाने किं भवति ढ प्रत्ययस्य स्थाने एय आदेशः भवति एय आदेशः भवति तर्हि अग्नि एय आदिवृद्धि आग्नि एय यस्य इति च इति इकारलोपः आग्न एय आग्नेय सुप्रत्यये अमादेशे पूर्वरूपे आग्नेयम् इति रूपम् आग्नेयम् इति रूपं भवति
कालेभ्यो भववत् इति अग्रिमं सूत्रम्। कालेभ्यो भववत्, कालेभ्यो भववत्, कालेभ्यः भववत् इति भवे अर्थे कालेभ्य कालवाचिभ्यः शब्देभ्यः तत्र भवम् इत्यर्थे येन विशेषणेन ये प्रत्ययाः वक्ष्यन्ते ते स अस्य देवता इत्यर्थे कालवाचिभ्यः तेनैव विशेषणेन भवन्ति इत्यर्थः। तत्र मनोरमा पश्यतु, मनोरमा प्रमाणं पश्यतु। तत्र कालवाचिभ्यः भवे अर्थे अर्थात् तत्र भवः इत्यर्थे कालवाचिभ्यः शब्दात् तत्र भवः इत्यर्थे किं भवति? भववत्, भवः इव, भववत् इत्युक्ते भवः इव। कालवाची कालविशेषवाची प्रातिपदिकेभ्यः सा अस्य देवता इत्यर्थे भवार्थे विहिताः प्रत्ययाः, भवार्थे विहित प्रत्ययाः भवन्ति इत्यर्थः। भवार्थे ये प्रत्ययाः विहिताः ते सर्वे प्रत्ययाः कस्मिन् अर्थे अपि भवति? सा अस्य देवता इत्यर्थे अपि कस्मात् शब्दात् भवति? कालवाचिभ्यः शब्देभ्यः भवति इत्यर्थः। कालवाचिभ्यः शब्देभ्यः किमस्ति? भववत् इति भवति। अतिदेशसूत्रमस्ति एकया दृष्ट्या, अतिदेशसूत्रमस्ति। भववत् इति अस्ति खलु, तत्र भवाधिकारः इति अधिकारः अस्ति शैक्षिकप्रकरणे। तत्र भवः इति सूत्रम्। तत्र भवः इति सूत्रात् अनृगयनादिभ्यः इति सूत्रपर्यन्तं पठामः वयं। तद् शैक्षिकप्रकरणे सर्वम् आगच्छति, अग्रे वयं पठामः। केवलं सूचनानिमित्तम् अत्र वदामि। तत्र भवः इत्यारभ्य अनृगयनादिभ्यः इति सूत्रपर्यन्तं तत्र कालवाची विषयं विशेषणं स्वीकृत्य तत्र प्रत्ययानां विधानमस्ति। तेषां तानि विशेषण तेभ्यः विशेषणेभ्यः सहितं तस्य अत्र सास्य देवता इति किं भवति? सास्य देवता इत्यर्थे अत्र किं भवति? प्रत्ययाः भवन्ति इति तस्य आशयः। तदेव भाववत् इति भवति। तत्र यद्यद् उक्तं तत्सर्वम् अत्रापि सास्य देवता इत्यर्थेपि भवति इत्यर्थः। भवार्थे यद्यद् विहितं तत्सर्वं सर्वे प्रत्ययाः तेन तैः विशेषणैः सह अत्रापि भवति इति। कालेभ्यो भववत् इति, कालेभ्यो भववत्। तत्र कालवाचिभ्यः उदाहरणद्वयमस्ति। मासिकमस्ति, प्रावृषेण्यम् इति शब्दद्वयं दत्तमस्ति अत्र। मासः देवता अस्य इति अस्ति। मासः देवता अस्य, मासिकम्। मासाय यद्ददाति, मासः देवता अस्य हविषः इत्यर्थे तत्र एकप्रत्ययः अस्ति। सामान्य एकप्रत्ययः अस्ति कालाठन्य, कालाठन्य इति अस्ति। ठन्य प्रत्ययः भवति, कालाठन्य। तत्र तद् भवार्थे विहितः प्रत्ययः। तत्र भवः इत्यर्थे कालाठन्य इति सूत्रेण ठन्य प्रत्ययः विधीयते। तत् ठन्य प्रत्ययः अत्रापि भवति मासशब्दात्। मासशब्दात् भववत् इति उक्तं खलु, भवप्रत्ययाः अत्रापि भवन्ति। तर्हि कालाठन्य इति सूत्रेण ठन्य, स ठन्य प्रत्ययः सा अस्य देवता इत्यर्थे अत्रापि भवति। तर्हि किं भवति? मासशब्दात् ठन्य प्रत्ययः भवति। मास ठन्य। ठ प्रत्यय, ठ इत्यस्य स्थाने इक आदेशः भवति। ठ इक, तर्हि मास इक इति भवति। मास इक। ठ इत्यस्य स्थाने ठस्य इकः इति इकादेशः। मास इक, यस्य इति च इति मासशब्दस्य अकारस्य लोपः। मास इक, मासिक। सुप्रत्यये
अमादेशे पूर्वरूपे मासिकम् इति रूपम्। मासिकम्। अपरः शब्दः अस्ति प्रावृषेण्यम्। प्रावृषेण्यम् इति अस्ति। प्रावृषेण्यम् इत्यत्र प्रावृट् इति वर्षा। प्रावृट् इत्युक्ते वर्षा इत्यर्थः। प्रावृषेण्यः इति सूत्रमस्ति। प्रावृषेण्यः इति तत्र भवः इत्यर्थे एण्यप्रत्ययः अस्ति। एण्य एण्य प्रावृषेण्य तत्र अस्ति। मनोरमायां पश्यतु प्रावृषेण्य इति अस्ति अत्र। प्रावृषेण्यम् इति प्रावृट् देवता अस्य इति विग्रहः प्रावृषेण्यः इति सूत्रम्। प्रावृषेण्यः इति एण्यप्रत्ययः अत्र भवति। प्रावृट् तर्हि कथं भवति? मूलशब्दः अस्ति प्रावृष। मूलशब्दः अस्ति प्रावृट् इति दृश्यते प्रथम एकवचने, परन्तु प्रावृट् प्रावृषौ प्रावृषः इति शुद्धरूपम् अस्ति। अयं षकारान्तशब्दः प्रावृष्। प्रावृष् इति शब्दात् एण्य इति प्रत्ययः। प्रावृष एण्य प्रावृष एण्य प्रावृषेण्य प्रावृषेण्य प्रावृषेण्य। सुप्रत्ययमादेशे पूर्वरूपे प्रावृषेण्यम् इति रूपम्। प्रावृषेण्यम्। अग्रिमं सूत्रमस्ति महाराज प्रोष्ठपदाद् ठञ्। महाराज प्रोष्ठपदाद् ठञ्। ठञ् प्रत्ययविधायकं सूत्रम्। महाराज प्रोष्ठपदाद् इति एकं पदं, ठञ् इति अपरं पदं, द्विपदं सूत्रम्। द्विपदं सूत्रम्। महाराज प्रोष्ठपदाद् ठञ्। सास्य देवता इति तत्र अनुवृत्ति। तद्धिताः ज्ञाप्रातिपदिकाद् प्रत्ययः परश्च। प्रथमान्त महाराज शब्दः प्रोष्ठपद शब्दः। एतत् प्रोष्ठपदा इति, तस्मात् किं भवति? सास्य देवता इत्यर्थे ठञ् प्रत्ययः भवति। ठञ् प्रत्ययः स्यात्। अर्थः स्पष्टः इति कृत्वा तत्र किमपि न। महाराजो वैश्रवणः। कः अस्ति महाराजः? महाराजो वैश्रवणः। वैश्रवणस्य नाम अस्ति महाराजः इति। वैश्रवणः नाम कुबेरः। महाराजो वैश्रवणः सः देवता अस्य इति। प्रोष्ठपद इति कालवाचकशब्दः। प्रोष्ठपदो देवता अस्य, सा अस्य देवता इत्यधिकारः इति। तर्हि प्रथमम् उदाहरणं महाराजिकम्। महाराजिकम्। महाराजिकम् किमर्थं महाराजिकम्? महाराजः देवता अस्य। आदिवृद्धि ठञ्। ठञ्। तर्हि महाराज ठञ् नित् अस्ति आदिवृद्धि। ठ इत्यस्य स्थाने इक आदेशः। तर्हि आदिवृद्धि भवति चेत् महाराज इक। महाराज इक। महाराज इक। यस्यति च इति अकारलोपः। महाराज इक महाराजिक। सुप्रत्यय अमादेशे पूर्वरूपे महाराजिकम्। महाराजिकम्। महाराजिकम् इति रूपम्। प्रोष्ठपदा देवता अस्य। अस्य विग्रहवाक्यं प्रोष्ठपदा देवता अस्य इत्यर्थे
प्रोष्ठपद इत्युक्ते पूर्वभाद्रपद। प्रोष्ठपद नाम किमस्ति? पूर्वभाद्रपद। स नक्षत्रमस्ति, सा देवता इत्यर्थे। पूर्वभाद्रपदा नक्षत्रं देवता अस्य इत्यर्थे प्रोष्ठपदा देवता। प्रोष्ठपदा ठ आदिवृद्धि। प्रौष्ठपद आकारलोपः यस्य च प्रौष्ठपद इक प्रौष्ठपदिक सुप्रत्यय आदेश पूर्वरूपे प्रौष्ठपदिकम् इति रूपं। प्रौष्ठपदिकम् इति रूपं। प्रौष्ठपदिकम् इति रूपं। देवता द्वन्द्वे च। देवता द्वन्द्वे च इति अग्रिमं सूत्रम्। पूर्वपदस्य इति अनुवृत्ति, उत्तरपदस्य इति अनुवृत्ति, किति इति अनुवृत्ति, तद्धिते श्वचामादेः इति अनुवृत्ति, अचोनिणिति वृद्धि अङ्गस्य। प्रसङ्गः भिन्नः अस्ति। सप्तमाध्यायस्य तेन कारणेन अनुवृत्तौ अपि भेदाः भवन्ति। इदानीं पर्यन्तं तद् एतत् सप्तमाध्यायस्य सूत्रमस्ति। सप्तमाध्यायस्य तृतीयपादस्य सूत्रमस्ति। देवता द्वन्द्वे इति वृद्धिविधायकं सूत्रमस्ति। वृद्धिविधायकं सूत्रमस्ति। किं किं परे? नित्त नित्त कित्त च परे इति। नीति नीति किति च परे किं भवति? पूर्वोत्तरपदयोः आद्यचः वृद्धिः स्यात् देवता द्वन्द्वे। यत्र देवता द्वन्द्वो वाची भवति तत्र किं भवति? यत्र वृद्धि यत्र अचोनिति निति निति किति च इति अनुवर्तते सर्वं तद्धिते श्वचामादेः इति अनुवर्तते। अत्र पूर्वोत्तरपदयोः आद्यचः वृद्धिः स्यात् नीति नीति किति च परे इति अस्ति। पूर्वपदस्य उत्तरपदस्य अत्र अग्निमरुतम् इति उदाहरणम्। मारुतम् अग्निमारुतम्। तत्र किमस्ति? अग्नि इति पूर्वपदं, मरुत् इति उत्तरपदं, द्वयोः अपि प्रथम अचः वृद्धिः भवति। तदेव पूर्व उत्तरपदयोः अर्थात् देवता द्वन्द्वे। देवता द्वन्द्वं नाम द्वे देवते। देवता द्वन्द्वं तत्र प्रथम देवतावाची शब्दः, उत्तरदेवतावाची शब्दः, तयोः द्वयोः अपि किं भवति? आदि अच्। तस्य किं भवति? वृद्धिः स्यात्। किं परे? नीति नीति किति च परे इत्यर्थः। नित् प्रत्यये परे, नित् प्रत्यये परे, कित् प्रत्यये च परे इत्यर्थः। आग्निमारुतम् अग्नामरुतौ देवते अस्या इति विग्रहवाक्यं। किमस्ति? अग्नामरुतौ देवते अस्या। अग्निश्च मरुच्च इति विग्रहवाक्यम्। अग्निश्च मरुच्च अग्नामरुतौ देवता द्वन्द्वे च इति आनङ्गादेश रूपमस्ति। पश्यतु अत्र किमस्ति? तत्र दत्तमस्ति अग्नामरुतौ देवता अस्या। तत्र पश्यतु अग्निश्च मरुच्च अग्नामरुतौ देवता द्वन्द्वे च इति आनङ्गादेशः। तर्हि तत्र मूलशब्दं किमस्ति? इदानीं प्रक्रियां पश्यामः। अग्निमरुत् इति अस्ति। अग्निमरुत् अग्निमरुत् इति शब्दात् अण् प्रत्ययः, सा अस्य देवता। अग्निमरुत् इति सा अस्य देवता इत्यर्थे अण् प्रत्ययः। नित् परे अस्ति। नित् परे अस्ति चेत् पूर्वशब्दस्य
आद्यचः वृद्धि इति आग्नि इति भवति। अग्नि आग्नि भवति। उत्तरपदस्य आद्यचः वृद्धि इत्युक्ते मरुत् शब्दस्य अकारस्य वृद्धि मारुत। तर्हि अग्निशब्दस्य आद्य चकारः तस्य वृद्धिः आग्नि। मरुशब्दस्य आद्य अचः अकारस्य वृद्धिः मारुत। तर्हि किं भवति आग्निमारुत इति भवति। आग्निमारुति आग्निमारुत आग्निमारुत् इति भवति। आग्निमारुत् आग्निमारुत् आग्निमारुत सुप्रत्ययमादेशे पूर्वरूपे आग्निमारुतम् इति रूपं भवति। आग्निमारुतम् स्पष्टम्? आग्निमारुतम् अग्नि अग्नामरुतौ देवतायस्य इति। अग्रे किमस्ति? न इन्द्रस्य परस्य तत्रैव सप्तमाध्यायस्य सूत्रम् अयं वृद्धिः इन्द्रशब्दे परे नास्ति इत्यर्थः। पूर्वोक्त वृद्धि अस्ति खलु, अयं परस्य इन्द्रस्य वृद्धिः न स्यात्। न इन्द्रस्य परस्य देवता द्वन्द्वे इति अनुवर्तते, इति इति अनुवर्तते, सर्वम् अनुवृत्ति समानं। तद्धितेष्वचामादेः अचोञ्यनिति वृद्धिः अङ्गस्य। अत्र किम् अस्ति? देवता द्वन्द्वे यदि परशब्दः इन्द्रः अस्ति तत्र वृद्धिः न स्यात् इत्यर्थः। इन्द्रशब्दः यदि परे अस्ति चेत् न भवति। यदा देवता द्वन्द्वे द्वौ देवतावाची शब्दयोः यदि उत्तरशब्दः इन्द्रशब्दः अस्ति चेत् तस्य किं न भवति? तस्य वृद्धिः न भवति इति निषेधसूत्रमस्ति, विधिनिषेधसूत्रमस्ति। न इन्द्रस्य परस्य। तत्र मनोरमां पश्यामः। देवता द्वन्द्वे च इत्युक्ता उभयपदवृद्धिः उत्तरपदस्य इन्द्रशब्दस्य न इत्यर्थः। सूत्रार्थः विस्तृतेन उक्तः। किं लिखितमस्ति पठन्तु। देवता द्वन्द्वे च इत्युक्ता उभयपदवृद्धिः उत्तरपदस्य इन्द्रशब्दस्य न। तर्हि ऐन्द्र इति न भवति, इन्द्र इत्येव तिष्ठति, ऐन्द्र इति न भवति। सौमेन्द्र इति सौमेन्द्रः चरुः इति अस्ति। सौमेन्द्रः चरुः नाम हविर्विशेषः। चरुः नाम हविः। तैत्तिरीये सोमेन्द्रं शामाकं चरुम् इति छान्दसम्। तत्र पश्यतु, यत् तैत्तिरीय उपनिषदि तैत्तिरीयब्राह्मणे इदं वाक्यं किमस्ति? सोमेन्द्रं श्यामाकं चरुम् इति प्रयोगः। तर्हि अत्र चरुविशेषणमस्ति। चरु नाम हविः। हवेः हविषः कश्चन प्रकारः। तर्हि कथं विग्रहवाक्यं भवति? सोमेन्द्रौ देवते अस्य इति विग्रहम्। सोमेन्द्रौ देवते अस्य। सोमश्च इन्द्रश्च इति सोमेन्द्र। तर्हि सोमेन्द्रौ देवते अस्य इति विग्रहे सोमश्च इन्द्रश्च सोमेन्द्रौ। सोमेन्द्र शब्दात् अण् प्रत्ययः, अस्य देवता इति अण् प्रत्ययः। सोमेन्द्र शब्दात्
सा अस्य देवता इति अण् प्रत्ययः सोमेन्द्र अ इदानीं देवता द्वन्द्वे च इति सूत्रेण पूर्वपदस्य उत्तरपदस्य च आद्यचः वृद्धिः प्राप्ते वृद्धि भवितुमर्हति केन सूत्रेण देवता द्वन्द्वे च इति सूत्रेण पूर्वपदस्य उत्तरपदस्य च आदिवृद्धिः भवितुमर्हति परन्तु तत्र किम् उक्तं नेन्द्रस्य परस्य इति सूत्रेण इन्द्रशब्दस्य वृद्धिनिषेधः इन्द्रशब्दस्य वृद्धिनिषेधः तर्हि किं भवति सौमेन्द्र इति भवति सौमेन्द्र सोमेन्द्र आसीत् सौमेन्द्र इति भवति यदा वृद्धिनिषेधः नास्ति चेत् सौमैन्द्र इति रूपं भवति स्म सौमैन्द्र अत्र किं भवति सौमेन्द्र इति रूपं भवति सुप्रत्यये अमादेशे पूर्वरूपे सौमेन्द्र चरुः इति अस्ति पुल्लिङ्गशब्दः सुप्रत्यये रुत्ते विसर्गे सौमेन्द्रः इति रूपं भवति सौमेन्द्रः परस्य इन्द्रस्य वृद्धिः न सौमेन्द्रः परस्य इति किम् इति प्रश्नः परस्य इति किम् पूर्वं भवति चेत् न भवति पश्यतु ऐन्द्राग्णः ऐन्द्राग्णः तत्र पूर्वमस्ति इन्द्रशब्दः तत्र अयं निषेधः नास्ति तदर्थमेव परस्य इति विशिष्य आचार्यः सूत्रे उक्तवान् परस्य इति यत्र कुत्रापि इन्द्रशब्दः भवति चेत् आदिवृद्धिनिषेधः नास्ति पररूपेण भवति चेदेव भवति पूर्वरूपे भवति चेत् न भवति पूर्वरूपे भवति चेत् वृद्धिः भवति पश्यतु ऐन्द्राग्णः इत्यत्र वृद्धिः अस्ति इन्द्रश्च अग्निश्च इन्द्राग्नौ इन्द्राग्नौ देवता इन्द्राग्नौ देवता देवते अस्य तर्हि उभयत्रापि वृद्धिः भवति इन्द्रशब्दस्य इकारस्य ऐकारः भवति अग्निशब्दस्य आकारः भवति तर्हि ऐन्द्राग्नि इति शब्दः ऐन्द्राग्नि ऐन्द्राग्नि अ यस्य च इति इकारलोपः ऐन्द्राग्न अ ऐन्द्राग्न सुप्रत्ययरुत्ते विसर्गे ऐन्द्राग्णः इति रूपं भवति तर्हि इन्द्रशब्दः यदि परे भवति चेत् वृद्धिनिषेधः पूर्वं भवति चेत् वृद्धिनिषेधः न तद् दर्शयितुमेव पूर्वपदस्य इति आचार्यः तत्र पदस्य इति उत्तरपदस्य इति अत्र आचार्यः परस्य इति शब्दस्य प्रयोगः दीर्घाच्च वरुणस्य इति अग्रिमं सूत्रम् दीर्घाच्च वरुणस्य दीर्घाद् परस्य वरुणस्य न वृद्धिः वृद्धिनिषेधसूत्रं देवताद्वन्द्वे च न इति अनुवर्तते देवताद्वन्द्वे इति अनुवर्तते अन्य सर्वं पूर्ववत् किं किं किति तद्धिदेष्वचामादेः अचोनिणिति वृद्धिः अङ्कस्य इति सर्वं यथा पूर्वं देवताद्वन्द्वे च इति सूत्रे यदा वयम् अनुवृत्तिं कृतवन्तः तद्वदेव अत्रापि